रुद्रमृत्युञ्जय स्तोत्रम्। आनन्दभैरव उवाच। श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी। मणिपुरे प्रकाशं च कथितं ज्ञाननिर्णयम्। अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियाम्। यस्य श्रवणमात्रेण पाठेन योगनिवसम्। श्री आनन्दभैरवी उवाच। परमानन्ददेवेश योगानामधिपप्रभो। स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम्। यज्ज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः। आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः। महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः। सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरम्। ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं। रुद्रं महाशक्तिसमाकुलाङ्गं। रौद्रात्मकं चारुहिमांशुशेखरं। कालं गणेशं सुमुखाय शङ्करं। मृत्युञ्जयं जीवनरक्षकं परं। शिवं परब्रह्मशरीरमङ्गलं। हिमांशुकोटिच्छविमादधानं। भजामि पद्मद्वयमध्यसंस्थितं। सर्वात्मकं कामविनाशमूलं। तं चन्द्रचूडं मणिपुरवासिनं। चतुर्भुजं ज्ञानसमुद्रयाढ्यं। पाशं मृगाक्षं गुणसूत्रव्याप्तं। धरामयं तेजसमिन्दुकोटिं। वायुं जलेशं गगनात्मकं परं। भजामि रुद्रं कुललाकिनीगतं। सर्वाङ्गयोगं जयदं सुरेश्वरं। शुक्रं महाभीमनयं पुराणं। प्राणात्मकं व्याधिविनाशमूलं। यज्ञात्मकं कामनिवारणं गुरुं। भजामि विश्वेश्वरशङ्करं शिवं। वेदागमानामतिमूलदेशं। तदद्भवं भद्रहितं परापरं। कालान्तकं ब्रह्मसनातनप्रियं। भजामि शम्भुं गगनादिरूढं। शिवागमं शब्दमयं विभाकरं। भास्वत्प्रचण्डानलविग्रहं ग्रहं। ग्रहस्थितं ज्ञानकरं करालं। भजामि शम्भुं प्रकृतीश्वरं हरं। छायाकरं योगकरं सुखेन्द्रं। मत्तं महामत्तकुलोत्सवाढ्यं। योगेश्वरं योगकलानिधिं विधिं। विधानवक्तारमहं भजामि। हेमाचलालङ्कृतशुद्धवेषं। वराभयादाननिदानमूलं। भजामि कान्तं वनमालशोभितं। चामूलपद्मामलमालिनं कुलं। स्वयं पुराणं पुरुषेश्वरं गुरुं। मिथ्याभयाह्लादविभाविनं भजे। भावप्रियं प्रेमकलाधरं शिवं। गिरीश्वरं चारुपदारविन्दं। ध्यानप्रियं ज्ञानगभीरयोगं। भाग्यास्पदं भाग्यसमं सुलक्षणं। शूलायुधं शूलविभूषिताङ्गं। श्रीशङ्करं मोक्षफलक्रियं भजे। नमो नमो रुद्रगणेभ्य एव। मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः। शक्तिप्रियेभ्यो विजयादिभूतये। शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं। विशालनेत्रं तनुमध्यगामिनं। महाविपद्दुःखविनाशबीजं। प्रज्ञादयाकान्तिकरं भजामि।
पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भवात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्रयक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि विद्याधरं वेदविधानकार्यं काव्यागतं नीतनिनादतोषं नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं वेदान्तवेद्यं कुलशास्त्रविज्ञं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि त्रिमूर्तिमूलाय जयाय सम्भवे हिताय लोकस्य वपुर्धराय नमो भयाञ्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातं मृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद्विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः मणिपुरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। आनन्दभैरव उवाच श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी मणिपुरे प्रकाशं च कथितं ज्ञाननिर्णयम् अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां यस्य श्रवणमात्रेण पाठेन योगनिवसं। श्री आनन्दभैरवी उवाच परमानन्ददेवेश योगानामधिपप्रभो स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परं यज्ज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं
कालं गणेशं सुमुखाय शङ्करं मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलं हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितं सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपुरवासिनं चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरं शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं वेदागमानामतिमूलदेशं तदद्भवं भद्रहितं परापरं कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतीश्वरं हरं छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलक्रियं भजे नमो नमो रुद्रगणेभ्य एव मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भवात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्रयक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि विद्याधरं वेदविधानकार्यं काव्यागतं नीतनिनादतोषं नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं वेदान्तवेद्यं कुलशास्त्रविज्ञं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं
भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि त्रिमूर्तिमूलाय जयाय सम्भवे हिताय लोकस्य वपुर्धराय नमो भयाञ्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातं मृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः मणिपुरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। आनन्दभैरव उवाच श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी मणिपुरे प्रकाशं च कथितं ज्ञाननिर्णयम् अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां यस्य श्रवणमात्रेण पाठेन योगनिवसं। श्री आनन्दभैरवी उवाच परमानन्ददेवेश योगानामधिपप्रभो स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम् यज्ज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करं मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलं हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितं सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपुरवासिनं चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरं शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं वेदागमानामतिमूलदेशं तदद्भवं भद्रहितं परापरं कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं
शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतीश्वरं हरं छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलक्रियं भजे नमो नमो रुद्रगणेभ्य एव मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भवात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्रयक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि विद्याधरं वेदविधानकार्यं काव्यागतं नीतनिनादतोषं नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं वेदान्तवेद्यं कुलशास्त्रविज्ञं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि त्रिमूर्तिमूलाय जयाय सम्भवे हिताय लोकस्य वपुर्धराय नमो भयाञ्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातं
मृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः। मणिपुरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। आनन्दभैरव उवाच श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी। मणिपुरे प्रकाशं च कथितं ज्ञाननिर्णयम्। अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां। यस्य श्रवणमात्रेण पाठेन योगनिवसम्। श्री आनन्दभैरवी उवाच परमानन्ददेवेश योगानामधिपप्रभो। स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात् परम्। यज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः। आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः। महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः। सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करं मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलम् हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितं सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपुरवासिनं चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरं शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं वेदागमानामतिमूलदेशं तदद्भवं भद्रहितं परापरं कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतीश्वरं हरं छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलक्रियं भजे
नमो नमो रुद्रगणेभ्य एव मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि। पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भवात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्रयक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि। विद्याधरं वेदविधानकार्यं काव्यागतं नीतनिनादतोषं नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं वेदान्तवेद्यं कुलशास्त्रविज्ञं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि। त्रिमूर्तिमूलाय जयाय सम्भवे हिताय लोकस्य वपुर्धराय नमो भयाञ्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातं मृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः मणिपुरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। आनन्दभैरव उवाच श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी मणिपुरे प्रकाशं च कथितं ज्ञाननिर्णयम् अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां यस्य श्रवणमात्रेण पाठेन योगनिवसम्। श्री आनन्दभैरवी उवाच परमानन्ददेवेश योगानामधिपप्रभो स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम् यज्ज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः
महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करं मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलं हिमांशुकोटिच्छविमादधानं भजामि पद्मद्वयमध्यसंस्थितं सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपुरवासिनं चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरं शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं यज्ञात्मकं कामनिवारणं गुरुं भजामि विश्वेश्वरशङ्करं शिवं वेदागमानामतिमूलदेशं तदद्भवं भद्रहितं परापरं कालान्तकं ब्रह्मसनातनप्रियं भजामि शम्भुं गगनादिरूढं शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं ग्रहस्थितं ज्ञानकरं करालं भजामि शम्भुं प्रकृतीश्वरं हरं छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलक्रियं भजे। नमो नमो रुद्रगणेभ्य एव मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भवात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्रयक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि विद्याधरं वेदविधानकार्यं काव्यागतं नीतनिनादतोषं
नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं वेदान्तवेद्यं कुलशास्त्रविज्ञं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि त्रिमूर्तिमूलाय जयाय सम्भवे हिताय लोकस्य वपुर्धराय नमो भयाञ्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातं मृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद्विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः मणिपुरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। श्रीरुद्रयामले उत्तरतन्त्रे महातंत्रोद्दीपने रुद्रमृत्युंजय जय जय श्री रुद्रार्पणमस्तु। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।